विशति हि गृहसक्तो यातनां मय्य भक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः कृष्ण। युवति झठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यं पुनरपि बत मुह्यत् एव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः कृष्ण। पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाद्वोपगामी मयि निहितमकामं कर्म तु दत्पदार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः कृष्ण। इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्गैः विमलमतिरथासौ भक्तियोगेन मोक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्यां कृष्ण। परम किं बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूय मयान्मे गुरुपवनपुरेश त्वय्युपादत्स्व భక్తిం కృష్ణ. కపిలోపదేశమును 15వ దశకము సమాప్తము. తృతీయ స్కంద పరిచ్ఛేదం సంపూర్ణం. హరే కృష్ణ.